अथ श्री ललिता कवचम्। सनत्कुमार उवाच। अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं, येन देवासुरनय जयी स्यात् साधकः सदा। सर्वतः सर्वदात्मानं ललिता पातु सर्वगा, कामेशी पुरतः पातु भगमाली त्वनन्तरम्। दिशं पातु तथा दक्षा, पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा, दिशं मे पातु कौणपिं। तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी। महाव्रजेश्वरी नित्या वायव्ये मां सदावतु, वामपार्श्वं सदा पातु इति मे ललिता। ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी। पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी। अधो नीलपताकाख्या विजया सर्वतश्च मां। करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा। पालयत्वनिशं चित्ता, चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि। पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा। स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति। नित्याः षोडशमां पातु गजारूढाः स्वशक्तिभिः। तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु रुक्षगता अपि। रथारूढाश्च मां पातु सर्वतः सर्वदारणे। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः। भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजाश्वद्विपि पञ्चास्य तार्क्ष्यारूढाखिलायुधाः। असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं। कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं। यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहद् उपाख्याने श्रीललिताकवचम्। ॐ तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम्। सनत्कुमार उवाच। अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं, येन देवासुरनय जयी स्यात् साधकः सदा। सर्वतः सर्वदात्मानं ललिता पातु सर्वगा, कामेशी पुरतः पातु भगमाली त्वनन्तरम्। दिशं पातु तथा दक्षा, पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा, दिशं मे पातु कौणपिं। तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी। महाव्रजेश्वरी नित्या वायव्ये मां सदावतु, वामपार्श्वं सदा पातु इति मे ललिता। ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी। पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी। अधो नीलपताकाख्या विजया सर्वतश्च मां। करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा। पालयत्वनिशं चित्ता, चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि। पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा। स्थैमित्याच्च सदा पातु
प्रेरयन्त्यः शुभं प्रति। नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः, तथा हयसमारूढः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु रुक्षगता अपि, रथारूढश्च मां पातु सर्वतः सर्वदारणे। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगतश्च तः। भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान्, द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजाश्वद्विपि पञ्चास्य तार्क्ष्यारूढाखिलायुधः, असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं, कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं, यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहदुपाख्याने श्रीललिताकवचम्। ॐ तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम्। सनत्कुमार उवाच अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं, येन देवासुरनय जयी स्यात् साधकः सदा। सर्वतः सर्वदात्मानं ललिता पातु सर्वगा, कामेशी पुरतः पातु भगमाली त्वनन्तरं। दिशं पातु तथा दक्षा पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपिं, तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी। महाव्रजेश्वरी नित्या वायव्ये मां सदावतु, वामपार्श्वं सदा पातु इति मे ललिता। ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी। पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी, अधो नीलपताकाख्या विजया सर्वतश्च मां। करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा, पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि, पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा, तैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति। नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः, तथा हयसमारूढः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु रुक्षगता अपि, रथारूढाश्च मां पातु सर्वतः सर्वदारणे। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च तः। भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान्, द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजाश्वद्विपि पञ्चास्य तार्क्ष्यारूढाखिलायुधः, असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं, कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं, यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहदुपाख्याने श्रीललिताकवचम्। ॐ तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम्। सनत्कुमार उवाच अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं, येन देवासुरनय जयी स्यात् साधकः सदा।
सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्षा पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपिं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महाव्रजेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः तथा हयसमारूढः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु रुक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदारणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्विपि पञ्चास्य तार्क्ष्यारूढाखिलायुधः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहद् उपाख्याने श्रीललिताकवचम् ॐ तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम् सनत्कुमार उवाच अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं येन देवासुरनय जयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्षा पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपिं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महाव्रजेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः तथा हयसमारूढः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु रुक्षगता अपि
रथारूढश्च मां पातु सर्वतः सर्वदारणे तार्क्ष्यारूढश्च मां पातु तथा व्योमगतश्च तः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकाङ्गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजश्वद्विपञ्चास्य तार्क्ष्यारूढाखिलायुधः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहदुपाख्याने श्रीललिताकवचम् ॐ तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम् सनत्कुमार उवाच अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं येन देवासुरनय जयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्षा पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपिं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महाव्रजेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः तथा हयसमारूढः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु रुक्षगता अपि रथारूढश्च मां पातु सर्वतः सर्वदारणे तार्क्ष्यारूढश्च मां पातु तथा व्योमगतश्च तः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकाङ्गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजश्वद्विपञ्चास्य तार्क्ष्यारूढाखिलायुधः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहदुपाख्याने श्रीललिताकवचम् ॐ तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम् सनत्कुमार उवाच अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं येन देवासुरनय जयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्षा पार्श्वं मे पातु सर्वदा
नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपिं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महाव्रजेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे लरिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा तैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः तथा हयसमारूढः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु रुक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदारणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकाङ्गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्विपि पञ्चास्य तार्क्ष्यारूढाखिलायुधः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहद् उपाख्याने श्रीललिताकवचम् ॐ तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम् सनत्कुमार उवाच अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं येन देवासुरनय जयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्षा पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपिं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महाव्रजेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे लरिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा तैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः तथा हयसमारूढः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु रुक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदारणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु देव्यश्च सर्वदा
भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजश्वद्विपञ्चास्य तार्क्ष्यारूढाखिलायुधः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहदुपाख्याने श्रीललिताकवचम्। ओं तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम्। सनत्कुमार उवाच अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं येन देवासुरनय जयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्षा पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपिं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महाव्रजेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः तथा हयसमारूढः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु रुक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदारणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजश्वद्विपञ्चास्य तार्क्ष्यारूढाखिलायुधः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहदुपाख्याने श्रीललिताकवचम्। ओं तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम्। सनत्कुमार उवाच अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं येन देवासुरनय जयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्षा पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपिं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महाव्रजेश्वरी नित्या वायव्ये मां सदावतु
वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा तैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः तथा हयसमारूढः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु रुक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदारणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्विपि पञ्चास्य तार्क्ष्यारूढाखिलायुधः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहद् उपाख्याने श्रीललिताकवचम् ॐ तत्सत् श्री ललितार्पणमस्तु। अथ श्री ललिताकवचम् सनत्कुमार उवाच अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं येन देवासुरनय जयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्षा पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपिं तथैव पश्चिमं भागं रक्षताद्वः निवासिनी महाव्रजेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी पातु मामूर्ध्वतः दक्ष्व देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा अयस्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा तैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडशमां पातु गजारूढः स्वशक्तिभिः तथा हयसमारूढः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु रुक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदारणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्विपि पञ्चास्य तार्क्ष्यारूढाखिलायुधः
असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। जय जय श्री बृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहद् उपाख्याने श्रीललिताकवचम्। ओं तत्सत् श्री ललितार्पणमस्तु।